श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। अस्तु, इदानीं वयम् आरम्भं कुर्मः। 80तमा कारिका। ह्यः वयं चर्चितवन्तः तत्र विषयद्वयं वयं ह्यः चर्चितवन्तः। तत्र स्फोटस्य अभिव्यञ्जकत्वं कथं भवति इति विषये स्फोटाभिव्यञ्जकत्वम् इन्द्रियस्यैव संस्कारः शब्दस्यैव उभयस्य वा क्रियते ध्वनिभिर्वादाः त्रयो अभिव्यक्तिवादिनाम् इति अभिव्यक्तिवादिनां मतत्रयम् अस्माभिः ह्यः दृष्टम्। तत्र इन्द्रियस्य संस्कारः भवति इति एकः पक्षः, विषयस्यैव संस्कारः भवति इति अपरः पक्षः, विषयस्य इन्द्रियस्य च संस्कारः भवति इति तृतीयः पक्षः। तत्र प्रथमपक्षः द्वितीयपक्षः च दृष्टान्तैः उपपादयितुम् आचार्यः तदनन्तरकारिकां कृतवान्। इन्द्रियस्यैव संस्कार समाधानाञ्चनादिभिः विषयस्य तु संस्कारः तद्गन्धप्रतिपत्तये इति कारिका आसीत्। तत्र इन्द्रियस्यैव संस्कारः भवति इत्यस्य उदाहरणाय समाधानम् अंजनादिभिः यथा चक्षुरिन्द्रियस्य संस्कारः क्रियते तेन सम्यक् दर्शनं भवति इव तत्रापि शब्दस्य संस्कारः क्रियते, शब्दस्य संस्कारः ध्वनिना क्रियते, तद् वस्तुतः श्रवणेन्द्रियेण श्रूयते इति। इन्द्रियस्यैव संस्कारः इति श्रवणेन्द्रियस्य संस्कारः क्रियते, विषयस्य संस्कारः क्रियते इति मृत्तिका गन्धः इत्यादि उदाहरणमपि तत्र प्रतिपादितं। तदेव विषयस्य तु संस्कारः तद्गन्धप्रतिपत्तये इति तत्रापि विवृतम्। तर्हि एवं विषयद्वयं तत्र प्रतिपाद्य तृतीयं पक्षं दृष्टान्तद्वारा उपपादयति। तृतीयं पक्षम् उपपादयितुम् आचार्यः तत्र अग्रिमा तत्र कारिका तत्र तस्य आरम्भः क्रियते, तद्वयं पठामः एकवारं, पठित्वा अग्रे गच्छामः। चक्षुषः प्राप्यकारित्वे चक्षुषप्राप्यकारित्वे तेजसा तु द्वयोरपि तेजसा तु तेजसा तु द्वयोरपि विषयेन्द्रिययोरिष्टः विषयेन्द्रिययोरिष्टः संस्कारः सक्रमोध्वनेः। संस्कारसक्रमोध्वनेः। पुनरेकवारं चक्षुषः प्राप्यकारित्वे चक्षुषप्राप्यकारित्वे तेजसा तु द्वयोरपि तेजसा तु तेजसा तु द्वयोरपि द्वयोरपि विषयेन्द्रिययोरिष्टः विषयेन्द्रिययोरिष्टः संस्कारः सक्रमोध्वनेः। संस्कारसक्रमोध्वनेः। अत्र अस्मिन् श्लोके इन्द्रियस्य विषयस्य च संस्कारः भवति यथा तद् दृष्टान्तरूपेण प्रतिपादयितुं श्लोकः। चक्षुषः प्राप्यकारित्वे तेजसा तु द्वयोरपि विषयेन्द्रिययोः इष्टः संस्कारः सक्रमः ध्वनेः इति पदच्छेदः। चक्षुषः प्राप्यकारित्वे तेजसा तु द्वयोरपि विषयेन्द्रिययोः इष्टः संस्कारः सक्रमः ध्वनेः इति तत्र पदच्छेदः। अन्वयः एवमस्ति। तत्र एवमस्ति
चक्षुषः प्राप्य चक्षुषः प्राप्यकारित्वे तु तेजसा विषयेन्द्रिययोः द्वयोः संस्कारः इष्टः भवति सः क्रमः ध्वनेः अपि इति तस्य अन्वयः। चक्षुषः चक्षुषः यथा चक्षुषः प्राप्यकारित्वे प्राप्यकारित्वं नाम यदा कमपि वस्तुविशेषं चक्षुषा वयं पश्यामः तर्हि तत्र प्राप्यकारित्वम् इति याचित् प्रक्रिया। प्राप्यकारित्वं नाम विषयदेशं गत्वा विषयग्राहकत्वम् इति। विषयदेशं गत्वा विषयग्राहकत्वम् अर्थात् अस्माकं नेत्र इन्द्रियं यत्र वस्तु अस्ति तावत्पर्यन्तं गच्छति इत्यर्थः। तदेव विषयदेशं गत्वा विषयग्राहकत्वम् अर्थात् दूरे घटः अस्ति, दूरे कुत्रचित् दूरे कश्चन घटः अस्ति, तर्हि तावत्पर्यन्तम् अस्माकं नेत्रं गच्छति। नेत्रं नाम दृश्यं, दृश्यं गच्छति, नेत्रं गच्छति। तद् तस्य वस्तुतः प्राप्यकारित्वम् इति उच्यते। प्राप्यकारित्वम् इति उच्यते तस्य। अर्थात् विषयदेशं गत्वा विषयग्राहकत्वम् इत्यर्थे प्राप्यकारित्वम् इति शब्दस्य प्रयोगः। यत्र दूरे अस्ति तर्हि दूरस्थाने तत्र किमपि दृश्यते, कुत्रचित् प्रकाशः अस्ति दूरे, तत्र प्रकाशे कश्चन घटः अस्ति, तर्हि इन्द्रियं प्राप्यकारी अस्ति। प्राप्यकारी इति कृत्वा किं भवति, चक्षुरिन्द्रियं यत्र घटः अस्ति तावत्पर्यन्तं गच्छति। इन्द्रियः स्वतन्त्रं गच्छति इति आशयः नास्ति, तस्य दृष्टिः, तर्हि तस्य तद्भवति। ततः किम्, एकनिमेषः, ततः किं भवति इत्युक्ते पुनः किं भवति, तत्र तावत्पर्यन्तं गत्वा तर्हि इन्द्रियस्य अनन्तरं घटस्य उभयस्यापि तत्र संस्कारः भवति इति तेषां मतम्। उभयस्यापि संस्कारः भवति, अर्थात् इन्द्रियस्य तेन सह प्राप्यकारित्वं, विषयदेशं गत्वा विषयग्राहकत्वं, तेजसा आलोकेन अथवा प्रदीपादिना द्वयोरपि तत्रापि प्रकाशः अस्ति, तत्रापि प्रकाशः अस्ति इति कृत्वा तद् दृश्यते, तर्हि विषयस्यापि संस्कारः भवति। अन्धकारे घटः अस्ति चेत् इन्द्रियं गच्छति चेदपि विषयग्रहणं न भवति, तर्हि इन्द्रियस्यापि संस्कारः भवति, विषयस्यापि संस्कारः भवति। इन्द्रियस्य संस्कारः कथं भवति, यत्र इन्द्रियं यत्र दूरे घटः अस्ति विषयः अस्ति तावत्पर्यन्तं गत्वा विषयग्राहकत्वम् इति इन्द्रियस्य कार्यम्। परन्तु तत्र वस्तुविशेषः यः अस्ति तस्यापि प्रकाशद्वारा संस्कारः भवति, तेन कारणेन सः घटः द्रष्टुं शक्यते, अन्यथा घटं द्रष्टुं वयं न शक्नुमः, प्रकाशः अपि अपेक्षितः। तर्हि विषयस्यापि संस्कारः भवति, विषयो नाम घटः, घटस्यापि संस्कारः भवति इत्युक्ते उभयदापि भवति, इन्द्रियस्यापि संस्कारः भवति, विषयस्यापि संस्कारः भवति, उभयोरपि संस्कारः भवति इत्यर्थः। तदेव तत्र उक्तम्, उभयोरपि संस्कारः, केवलम् इन्द्रियस्य इत्यपि नास्ति, केवलं विषयस्य इत्यपि नास्ति। तत्र इन्द्रियस्य प्राप्यकारित्वं, तदनन्तरं पुनः विषयस्य तत्र प्रकाशरूपेण तत्र संस्कारः इति उभयं। तदेव चक्षुषः प्राप्यकारित्वे तु इति, चक्षुषः प्राप्यकारित्वे नाम चक्षुषः विषयदेशं गत्वा विषयग्राहकत्वे तेजसः विषयेन्द्रिययोः द्वयोः, तेजसा इति तत्र प्रकाशेन, तेजसा प्रकाशेन कस्य कस्य संस्कारः भवति, द्वयोः संस्कारः इष्टः प्रकाशेन। कस्य कस्य, इन्द्रियस्यापि संस्कारः भवति प्रकाशेन, विषयस्यापि संस्कारः भवति। प्रकाशः अस्ति इति कृत्वा चक्षुरिन्द्रियं तावत्पर्यन्तं गच्छति, अन्यथा तत्र अन्धकारे तु न गच्छति।
प्रकाशः अस्ति इति कृत्वा घटः प्रकाशितः भवति। विषयस्यापि संस्कारः अस्ति अत्र प्रकाशेन, इन्द्रियस्यापि प्रकाशेन संस्कारः भवति। द्वयोः संस्कारः इष्टः इति उक्तम्। चक्षुषः प्राप्यकारित्वे तु तेजसा विषयेन्द्रिययोः, विषयस्य इन्द्रियस्य च विषयेन्द्रिययोः द्वयोः संस्कारः इष्टः इष्टः भवति भवति इति अस्माभिः योजनीयम्। इष्टः भवति इति अस्माभिः योजनीयम्। सः क्रमः, पूर्वोक्तः यः क्रमः भवति सः क्रमः कस्यापि ध्वनेरपि, ध्वनेः अपि एवमेवं भवति। कथं? तत्रापि ध्वनि अर्थात् तत्र ध्वनेः अपि एवमेवं। ध्वनिः श्रवणेन्द्रियस्यापि संस्कारः क्रियते ध्वनिना, शब्दस्यापि संस्कारः भवति, उभयतापि भवति। उभयोरपि संस्कारः भवति ध्वनिना इति। कस्य कस्य शब्दस्यापि संस्कारः क्रियते, इन्द्रियस्यापि संस्कारः क्रियते, श्रवणेन्द्रियस्य। तर्हि उभयतापि श्रवणेन्द्रियस्यापि संस्कारः, तर्हि संस्कृतः श्रवणेन्द्रियः संस्कृतस्य शब्दस्य अवगमनं करोति इत्यर्थः, अवगमनं भवति इत्यर्थः। तत्रापि इन्द्रियस्यापि संस्कारः भवति ध्वनिना, विषयस्य शब्दस्यापि संस्कारः भवति। यदा वयं घटस्य दर्शनविषये उक्तं, चक्षुरिन्द्रियस्यापि संस्कारः भवति प्रकाशेन, घटस्यापि घटरूपस्य विषयस्यापि तत्र संस्कारः भवति प्रकाशेन। तद्वदत्र प्रकाशस्य स्थाने ध्वनिः, ध्वनिना शब्दस्यापि संस्कारः इत्युक्ते विषयस्य संस्कारः, श्रोत्रेन्द्रियस्य च संस्कारः। तर्हि एवम् उभयता संस्कारः भवति इति तत्र दृष्टान्तम् उपयुज्य तस्य विवरणम् आचार्यः करोति। तर्हि तत्र एवमेव ध्वनिना श्रवणेन्द्रियस्य शब्दस्य च संस्कारः भवति इति स्फोटाभिव्यक्तिविषये एवं नियमः प्रतिपादितः अथवा एवं कल्पनाः प्रतिपादितः। तत्र उक्तं, पश्यतु, अत्र विवरणग्रन्थे दीपेन विषये तमोरूप अपवारणनिवृत्तिरूपः चक्षुषि च चक्षुरश्मिवर्धनरूपः संस्कारः क्रियते इति। तत्र उभयता अस्ति। तत्र एवमेव भवति। इतः दीपेन, दीपेन किं करोति? दीपेन वस्तुतः किं भवति? तमोरूप आवरण निवृत्तिरूपत्वम् अस्ति। तमोरूप आवरणं भवति, तस्य निवृत्ति भवति दीपेन। चक्षुषि पुनः चक्षुरश्मिवर्धनरूपः संस्कारः, चक्षुरश्मिवर्धनं भवति तावत्पर्यन्तं। यदि यत्र दूरे प्रकाशः अस्ति, चक्षुः रश्मिः तावत्पर्यन्तं गच्छति। यदि अंधकारः अस्ति चेत् न गच्छति, तद् ब्लाक् भवति। तर्हि एवं क्रियते। ध्वनिना च शब्द श्रोत्रेन्द्रिययोः अतीन्द्रियः कश्चन संस्कारः क्रियते इति अस्ति। अर्थात् ध्वनिनापि किं भवति? शब्द श्रोत्रेन्द्रिययोः द्वयोरपि, अर्थात् शब्दस्यापि संस्कारः, श्रोत्रेन्द्रियस्यापि अतीन्द्रियः कश्चन संस्कारः क्रियते इत्येव। तर्हि एवं तत्र उभयतापि संस्कारः भवति इति तृतीयः पक्षः। ह्यः तु इन्द्रियस्यैव संस्कारः क्रियते इति प्रथमं पक्षं वयं दृष्टान्तेन दृष्टवन्तः। विषयस्यैव संस्कारः क्रियते इति द्वितीयः पक्षः, तदपि अस्माभिः दृष्टम्। इदानीम् एतया कारिकया पूर्णं द्वयोरपि, अर्थात् इन्द्रियस्य विषयस्य च संस्कारः क्रियते इति तत्रापि दृष्टान्तेन प्रतिपादितं। पुनरेकवारं अन्वयं दृष्ट्वा अग्रे गच्छामः। एतावदेव एतस्य विषये वक्तव्यमस्ति। चक्षुषः प्राप्यकारित्वे, चक्षुषः प्राप्यकारित्वम् इति पक्षे, अर्थात् चक्षुषः प्राप्यकारित्वम् इति विषयदेशं गत्वा विषयग्राहकत्वं। चक्षुरश्मयः
यत्र विषयः भवति तावत्पर्यन्तं गच्छति इत्यर्थः। प्राप्यकारित्वे विषयदेशं गत्वा विषयग्राहकत्वे इत्यर्थः। तेजसा विषयेन्द्रिययोः तेजसा प्रकाशेन विषयेन्द्रिययोः विषयस्य इन्द्रियस्य च द्वयोः संस्कारः इष्टः भवति इति योचनीयं भवति। सः क्रमः ध्वनेरपि भवति इति आशयः। सः क्रमः अर्थात् इन्द्रियस्य विषयस्य च संस्कारः इति यः क्रमः उक्तः सः क्रमः ध्वनेः अपि भवति इति आशयः। ध्वनेरपि भवति इति आशयः। एतावदेव एतस्मिन् विषये वक्तव्यमस्ति। सरला कारिका अस्ति, तावदेव विवरणं कर्तव्यमस्ति। पठित्वा वयम् अग्रे गच्छामः। चक्षुषः प्राप्यकारित्वे प्राप्यकारित्वे तेजसा तु द्वयोरपि तेजसा तु द्वयोरपि विषयेन्द्रिययोरिष्टः विषयेन्द्रिययोरिष्टः संस्कारः सक्रमोध्वनेः संस्कारः सक्रमोध्वनेः चक्षुषः प्राप्यकारित्वे चक्षुषः प्राप्यकारित्वे तेजसा तु द्वयोरपि तेजसा तु द्वयोरपि विषयेन्द्रिययोरिष्टः विषयेन्द्रिययोरिष्टः संस्कारः सक्रमोध्वनेः संस्कारः सक्रमोध्वनेः इदानीं स्फोटाभिव्यक्तिविषये पक्षत्रयं प्रतिपादितं। स्फोटस्य अभिव्यक्तिविषये एवं ध्वनेः ग्रहणविषये अपि अभिव्यक्तिवादिनां मतत्रयमस्ति। यदा स्फोटाभिव्यक्तिविषये मतत्रयमुक्तम्, इन्द्रियस्यैव संस्कारः, विषयस्यैव संस्कारः, इन्द्रियस्य विषयस्य च संस्कारः इति मतत्रयम्। एवमेवं तत् स्फोटाभिव्यक्तिविषये उक्तम्। एवमेवं ध्वनिग्रहणविषये इदानीं स्फोट अभिव्यक्ति इति एकः विषयः, स्फोटस्य अभिव्यक्ति, ध्वनेः ग्रहणम् इति द्वितीयः विषयः। तर्हि तस्मिन् विषये ध्वनिग्रहणविषये अपि अभिव्यक्तिवादिनां शब्दाभिव्यक्तिवादिनां मतत्रयमस्ति। तत्रापि मतत्रयमस्ति। तत्र तस्मिन् विषये प्रतिपादयितुम् आचार्यः आरभते। तत्र स्फोटाभिन्न तत्र एतया कारिकया तस्य आरम्भः भवति, स्फोटरूपाविभागेन इति। तत्रापि एवमस्ति, कारिका एषा कारिका अस्ति 81तमकारिकातः 84तमकारिकापर्यन्तं चतस्रः कारिकाः 81, 82, 83, 83, 84 इति चतस्रः कारिकाः। ताभिः कारिकाभिः ध्वनेः अभिव्यक्तौ मतत्रयं तस्मिन् विषये प्रतिपादयति। एतत् सर्वम् अहं बुद्ध्या वदामि, एतत् सर्वं शार्ट् नोट्स् इव भवन्ति। अर्थात् मतत्रयं स्फोटाभिव्यक्तिविषये मतत्रयं प्रतिपादयता, अथवा ध्वनिग्रहणविषये अभिव्यक्तिवादीनां मतत्रयं प्रतिपादयता, एतत् सर्वं शार्ट् नोट्स् भवन्ति। तर्हि तदर्थमेव अहम् एकैकं वदामि। तर्हि 71 to 81 to 84 ध्वनि तस्य अभिव्यक्तौ मतत्रयम् इति विषयः। तत्र वयं पश्यामः, वयं पठामः एकवारं, तदनन्तरं पुनः तस्य विवरणं करिष्यामि। स्फोटरूपाविभागेन स्फोटरूपाविभागेन ध्वनिर्ग्रहणमिष्यते। ध्वनिर्ग्रहणमिष्यते। कैश्चित् ध्वनिरसंवेद्यः
कश्चित् ध्वनिरसंवेद्यः स्वतन्त्रोऽन्यै प्रकल्पितः। स्वतन्त्रो नैप्रकल्पितः। पुनरेकवारं तत्र किञ्चित् दूरे दूरे दत्तमस्ति। स्फोटरूपाविभागेन स्फोटरूपाविभागेन ध्वनेर्ग्रहणमिष्यते। ध्वनिर्ग्रहणमिष्यते। कश्चित् ध्वनिरसंवेद्यः कश्चित् ध्वनिसंवेद्यः स्वतन्त्रोऽन्यै प्रकल्पितः। स्वतन्त्रो नैप्रकल्पितः। पदच्छेदं पश्यामः। स्फोटरूप अविभागेन इति एकं पदं। स्फोटरूपाविभागेन ध्वनेः ग्रहणम् इष्यते। ध्वनेः ग्रहणम् इष्यते। कश्चित् ध्वनिः असंवेद्यः स्वतन्त्रः अन्यैः प्रकल्पितः इति। स्फोटरूप अविभागेन ध्वनेः ग्रहणम् इष्यते। कश्चित् ध्वनिः असंवेद्यः स्वतन्त्रः अन्यैः प्रकल्पितः इति अस्ति। तत्र कश्चित् कश्चित् इति केचन आचार्याः स्फोटरूप अविभागेन ध्वनेः ग्रहणम् इष्यते। स्फोटरूप अविभागेन किं भवति? ध्वनेः ग्रहणम् इष्यते। स्फोटस्वरूपात् अभिन्नम् अर्थात् भिन्नं नास्ति ध्वनिः इति केचन ग्रहणं कुर्वन्ति। अर्थात् ध्वनि अनन्तरं शब्दः स्फोटः तयोः भेदः नास्ति। भेदेन विना ध्वनेः ग्रहणं भवति इष्यते इति केचन अङ्गीकुर्वन्ति। यदा उदाहरणं तस्य किञ्चित् प्रतिपादयामि। यदा कश्चन स्फटिकः किञ्चित् स्फटिकमस्ति कुत्रचित्, तस्य कोऽपि वर्णः नास्ति। स्फटिकस्य वर्णः नास्ति। स्फटिकः शुद्धः। परन्तु तस्य समीपम् एकं जपाकुसुमं स्थापयामः। यदि जपाकुसुमं स्थापयामः तस्य स्फटिकस्य वर्णः रक्तवर्णः दृश्यते। जपाकुसुमम् इति जस्वन्त् अस्ति। तर्हि तत् स्थापयति तर्हि तत्र तस्य रक्तवर्णः अस्ति पुष्पस्य। तस्य पुष्पस्य रक्तवर्णः कुत्र भवति? स्फटिके प्रतिबिम्बते। तर्हि तत्र बोधविषयः रक्तवर्णः स्फटिकः भवति अस्माकं। तत्र किमस्ति? वयं रक्तवर्णं स्फटिकं पश्यामः। साक्षात् वयं पश्यामः चेत् रक्तवर्णं स्फटिकमेव पश्यामः। वयं जानीमः रक्तवर्णः तु स्फटिकस्य नास्ति, जपाकुसुमस्य अस्ति। तथापि दर्शनमात्रे कथं भवति? दर्शनमात्रे तु रक्तः स्फटिकः इत्येव भवति। जपाकुसुमरूपानुषक्तः एव स्फटिकादिकी गृह्यते। तथा तत्र एवमेव तर्हि एवमेवं ध्वनिरूपेण मिश्रितः अनुषक्त एव स्फोटः गृह्यते। तत्र स्फोटः अपि एवमेवं भवति। तद् ध्वनिना अनुषक्तः एव गृह्यते। तत्र मिलित्वा एव, अर्थात् तद् भिन्नं भिन्नं नास्ति, अभिन्नम् अस्ति। तदेव तत्र उक्तं विवरणग्रन्थे। पश्यतु, कश्चित् यथा जपाकुसुमरूपानुषक्तः एव स्फटिकादिः गृह्यते तथा ध्वनिरूपानुषक्त एव स्फोटः गृह्यते इति स्फोटरूप अविभागेन इति। स्फोटरूप अविभागेन इत्यस्य एषः आशयः। कथं? ध्वनिरूपानुषक्तः एव स्फोटः गृह्यते। स्फोटरूपं तेन कारणेन अविभक्तमस्ति। अर्थात् तत्र किमस्ति? यदा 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 उदाहरणाय
अन्यदपि एकम् उदाहरणं पश्यामः। अन्धकारे कश्चन वस्तुः, घटः अन्धकारे अस्ति। तत्र प्रकाशेन सः विषयः अवबुद्धः भवति। तर्हि प्रकाशः प्रथमं भवति, तदनन्तरं तत्र यद् वस्तु अस्ति तस्य बोधः भवति इति नास्ति। प्रकाशेन युक्त वस्तुः तस्यैव बोधः भवति, भिन्नं भिन्नं नास्ति। यदा अन्धकारे कुत्रचित् एकः प्रकाशः, तत्र कश्चन घटः, तर्हि तस्य घटस्य अवगमनकाले प्रकाशयुक्तवस्तुनः एव ग्रहणं भवति खलु, भिन्नं भिन्नं न भवति। प्रकाशस्य भिन्नग्रहणं भवति, तदनन्तरं वस्तुनः भिन्नं ग्रहणं भवति इति नास्ति। एतद्द्वयमपि मिलित्वैव बोधविषयः भवति। एवमेव तत्र विभागीयदर्शनं नास्ति। प्रथमं प्रकाशः, तदनन्तरं वस्तुः इति विभागीयदर्शनं तत्र नास्ति, अविभागः अस्ति। सः अविभागः ध्वनेः ग्रहणविषये अपि अस्ति इति। ध्वनेः ग्रहणविषये अपि तत्र एवमेव अस्ति इति आचार्यस्य मतं। तत्र ध्वनिग्रहणविषये अपि भिन्नं भिन्नं विभागेन विभागशः ग्रहणं न भवति। प्रथमं प्रकाशः, तदनन्तरं पुनः वस्तु, तथा नास्ति। एवमेव प्रथमं ध्वनिः, तदनन्तरं शब्दः इति विभागदर्शनं तत्र नास्ति इति आचार्यस्य एकं मतं। तदेव तत्र तस्य विषये वक्तुमेव स्फोटरूप अविभागेन इति शब्दः प्रयुक्तः। स्फोटरूप अविभागेन इति शब्दस्य आशयः सः। अर्थात् कैश्चित् केचन आचार्याः स्फोटरूप अविभागेन ध्वनेः ग्रहणम् इष्यते, ध्वनेः ग्रहणं ते तथा इच्छन्ति, तथा अङ्गीकुर्वन्ति। अन्यैः केचन अन्ये आचार्याः सन्ति, ते आचार्याः कथं गृह्णन्ति? स्फोटोपलब्धौ, स्फोटोपलब्धौ इति शब्दः तत्र नास्ति, तत्र अस्माभिः स्वीकर्तव्यं सः शब्दः। अन्यैः स्फोटोपलब्धौ, स्फोटस्य उपलब्धौ ध्वनिः असंवेद्यः इति कल्प्यते। ध्वनिः असंवेद्यः इति कल्प्यते इति अन्येषां मतं। कैश्चित् अन्यैः स्फोटोपलब्धौ ध्वनिः असंवेद्यः इति कल्प्यते, असंवेद्यः इति कल्प्यते। असंवेद्यः इत्युक्ते किमस्ति? असंवेद्यः इत्युक्ते तत्र ध्वनेः किं नास्ति, स्फोटे ध्वनेः भासः नास्ति इति असंवेद्यता। स्फोटे ध्वनेः भासः नास्ति। ध्वनि केवलं स्फोटस्य ज्ञानं ददाति। ध्वनिः केवलं स्फोटस्य शब्दस्य ज्ञानं ददाति। स्वयं ज्ञानस्य विषयः न भवति। स्वयं ज्ञानस्य विषयः ध्वनिः न भवति। तद् केवलं किं करोति? स्फोटस्य ज्ञानं ददाति। कथमस्ति इत्युक्ते, यदा इन्द्रियाणि भवन्ति अस्माकम्, इन्द्रियाणि वस्तूनां ज्ञानं ददति। बोधे इन्द्रियाणां किमपि विषयः नास्ति। तत्र बोधे यदा चक्षुरिन्द्रियं, चक्षुरिन्द्रियेण वयं किमपि पश्यामः, तस्य ज्ञानं भवति। तस्य ज्ञानं भवति इति कृत्वा तत्र ज्ञाने तस्य इन्द्रियस्य किमपि रोल् नास्ति। इन्द्रियस्य कार्यं केवलं तस्य ज्ञानं तावदेव। तत्पुनः पुनः बुद्धिविषयः, पुनः तत्र इन्द्रियस्य किमपि रोल् नास्ति। तद् केवलं ज्ञानं कारयति। बोधे इन्द्रियस्य किमपि स्थानं नास्ति। तथा भवति लोके। एवमेवं ध्वनयः स्फोटं ग्राहयन्ति। ध्वनयः किं कुर्वन्ति?
स्फोटं ग्राहयन्ति ग्राहयति बोधे तेषां भागभागित्वं नास्ति ध्वनीनां बोधे ध्वनीनां भागभागित्वं नास्ति यदा वयं दृष्टवन्तः उदाहरणं तत्र किमपि इन्द्रियं नाम तद् वस्तु अस्ति यदा गन्धः अस्ति इति बोधः जायते नासिकया तदनन्तरं तस्य कार्यं समाप्तं गन्धग्रहणे तद् सहायकं भवति तदनन्तरं पुनः अवशिष्टबुद्धिविषये जिग्रा नासिकायाः किमपि कार्यं नास्ति चक्षुरिन्द्रियस्यापि एवमेव अस्ति दर्शनपर्यन्तं यत्किमपि वस्तुविशेषस्य दर्शनपर्यन्तं चक्षुरिन्द्रियस्य कार्यं बुद्धौ चक्षुरिन्द्रियस्य किमपि कार्यं नास्ति तावदेव तस्य कार्यं एवमेव शब्दस्य ग्रहणे ध्वनिः कारणं भवति तावदेव अस्ति परन्तु तत्र तेन सह कोऽपि भागभागित्वं नास्ति असंवेद्यता संवेद्यता नास्ति तेन कारणेन असंवेद्यः इति उक्तम् अस्माभिः असंवेद्यानि भवन्ति इन्द्रियाणि यदा विषयप्रतिपत्तिं जनयन्त्यपि इन्द्रियाणि तत्र विवरणं पश्यतु तत्र अस्ति एतदेव विवरणं पठन् अस्मि कैश्चित् विषयप्रतिपत्तिं जनयन्त्यपि इन्द्रियाणि असंवेद्यानि भवन्ति यदा विषयप्रतिपत्तिं जनयन्ति इन्द्रियाणि विषयप्रतिपत्तिं जनयन्ति इन्द्रियाणि यदा पश्यतु यदा उदाहरणाय तत्र बोधौ यदा वयं मरीचिकां पश्यामः इति कृत्वा चक्षुरिन्द्रियस्य अनुभवः न भवति मरीचिकायाः कटु नेत्रेण भवति तद्दूरे अस्ति तद् दृश्यते केवलं इदानीं मरीचिका अस्ति इति ज्ञानम् अभवत् ततोपि अधिकं तत्र किमपि रोल् नास्ति तस्य तदेव तत्र वदति यथा विषयप्रतिपत्तिं जनयन्त्यपि इन्द्रियाणि असंवेद्यानि तथा स्फोटप्रतिपत्तिं जनयन्नपि ध्वनिः असंवेद्यः इष्यते इति तस्य आशयः एवं स्फोटप्रतिपत्तिं जनयन्नपि स्फोटप्रतिपत्तिः भवति तज्जनयन्नपि ध्वनिः असंवेद्यः इष्यते विषयप्रतीत्य अन्यथा अनुभवाय अनुमेय किमपि इन्द्रियं नाम अस्ति तत्र एवं दृश्यते इति तस्य आशयः तर्हि तद् वस्तुतः द्वितीयः पक्षः अर्थात् तत्र पक्षे किमस्ति ध्वनिः असंवेद्यः इति द्वितीयः पक्षः प्रथमपक्षे तथा नास्ति तत्र तु स्फोटरूप अविभागेन ध्वनेः ग्रहणमिष्यते इति प्रथमः पक्षः तथा अस्ति द्वितीयः पक्षः ध्वनिः असंवेद्यः इति द्वितीयः पक्षः पुनरन्यैः इतोपि एकः पक्षः पुनरन्यैः स्वतन्त्रः प्रकल्पितः इति तृतीयः पक्षः केवलं शुद्ध ध्वनेः एव ग्रहणं भवति इति तेषां पक्षः तृतीयः पक्षः ध्वनेः स्फोटेन सह मिश्रणं नास्ति केवल ध्वनेः अपि ग्रहणं भवति यदा वयम् अर्थबोधं न भवति कदाचित् परन्तु ध्वनिः तु श्रूयते एव दूरतः यदा अहम् इदानीम् अत्र केरळे अस्मि अहं मम अत्र जनैः सह मलयाळभाषायां वार्तां करोमि तर्हि भवन्तः ध्वनिं श्रोतुं शक्नुवन्ति अवगन्तुं न शक्नुवन्ति परन्तु श्रोतुं शक्नुवन्ति तर्हि तस्य स्वतन्त्रता अस्ति एव ध्वनेः स्वतन्त्रता तु अस्ति एव तेन कारणेनैव यदा वयं ध्वनिज्ञानं तु भवति एषः किमपि तु वदति अहम् अवगन्तुं न शक्नोमि परन्तु सः पुरतः किमपि वदति इति तु ज्ञानं भवति तर्हि किं वदति सः किं तदेव वदति यां भाषां वयं न जानीमः तां भाषां शृणुमः तां भाषां श्रुत्वा वयं अर्थज्ञानं न भवति अर्थात् तस्य
किं भवति तस्य अर्थज्ञानं न भवति चेदपि ध्वनिज्ञानं तु भवत्येव ध्वनिज्ञानं तु भवति श्रूयते किमपि तथा वदति यदा यदा वयं गृहे उपविशामः चेत् यदा कदाचित् गृहे यदा पाल् इति भवति गृहगोधिका तस्य ध्वनिः भवति तदा वयं तस्य अर्थं न अवगच्छामः परन्तु वयं वदामः अरे अरे तस्य ध्वनिः श्रूयते तत्र ध्वनिग्रहणं भवति एवं भिन्न भिन्न शब्दानां ध्वनीनां ग्रहणं तु भवत्येव ध्वनिज्ञानं तु भवति तर्हि ध्वनिः स्फोटात् भिन्नं तथा स्वतन्त्रं च अस्ति तेन कारणेन एवं तत् श्रोतुं शक्यते तत्र अस्माकं कर्णपर्यन्तम् आगच्छति तद् वयं श्रोतुं शक्नुमः इति एवम् एकः शब्दः बहु दूरतः श्रूयते तथापि स्फोटेन सह सम्बन्धः नास्ति चेदपि ध्वनिः श्रूयते दूरतः कश्चन शब्दः अर्थः न ज्ञातः अस्माकं भाषा परिचिता भाषा अस्ति परन्तु किमस्ति स्पष्टश्रवणं न भवति तेन कारणेन किं भवति तत्रापि एवम् अस्ति तत्रापि एवम् अस्ति ध्वनिः श्रूयते अर्थः न भवति अर्थज्ञानं न भवति स्पष्टता न भवति तावदेव अस्ति इति तृतीयः पक्षः इत्युक्ते ध्वनि स्फोटात् स्वतन्त्रमस्ति इति तस्य पक्षः तदेव स्वतन्त्रः अन्यैः प्रकल्पितः इति स्वतन्त्रः अन्यैः प्रकल्पितः महाभाष्ये कश्चन एका कारिका अस्ति तां कारिकाम् अत्र अस्ति वा इति न दृश्यते आम् अत्र न दृश्यते इति मन्ये परन्तु अहं वदामि तत्र किञ्चित् एका कारिका अस्ति महाभाष्ये तत्र एवमस्ति ध्वनिः स्फोटश्च शब्दानां ध्वनिस्तु खलु लक्ष्यते अल्पो महाश्च केषांचित् उभयं तत्स्वभावतः इति कारिका अस्ति ध्वनिः स्फोटश्च शब्दानां ध्वनिस्तु खलु लक्ष्यते अल्पो महाश्च केषांचित् उभयं तत्स्वभावतः इति तत्र कारिका इत्युक्ते व्यञ्जकः ध्वनिः व्यङ्ग्यः स्फोटः व्यञ्जकः ध्वनिः व्यङ्ग्यः स्फोटः शब्दानां तदा शब्दानां व्यञ्जकस्वरूप ध्वनिः किं भवति द्रुता मध्यमा विलम्बिता रूपेण भिन्न कालस्वभावेन भवति अर्थात् ध्वनिः स्फोटश्च शब्दानाम् इति अस्ति शब्दानां ध्वनिः स्फोटश्च भवति तत्र व्यञ्जकध्वनिः अपि भवति व्यङ्ग्यस्फोटः अपि भवति शब्दः ध्वनिस्तु खलु लक्ष्यते कथं लक्ष्यते ध्वनिस्तु कथं लक्ष्यते द्रुत मध्यमा विलम्बिता इत्यादि रूपेण तस्य लक्षणं भवति अल्पो महाश्च केषांचित् उभयं तत्स्वभावतः एतद् द्वयोः स्वभावः अस्ति अर्थात् ध्वनौ द्रुत मध्यमा विलम्ब इत्यादि सर्वं भवति परन्तु स्फोटस्य तु कालभेदः नास्ति तत्र अल्पः महान् इत्यादि सर्वं ध्वनेः भेदः शब्दस्य तु नास्ति स्फोटस्य तु नास्ति इति उभयं तत्स्वभावतः इत्युक्ते तत् उभयं द्वयोः स्वभावः अस्ति इति तत्र अत्रापि अस्ति महोदय अस्ति वा
हिंदी अस्ति न 64 पेज नंबर आम अतः हाँ दूसरे लोगों का मत है उसके नीचे एवं एवं स्पष्ट चायं पक्षः ध्वनिस्फोटश्च शब्दानां हम्म ध्वनिस्तु खलु लक्ष्यते अल्पो महाश्च केषाञ्चित् उभयं तत्स्वभावतः इति भाष्ये अपरसूत्रे अस्ति ध्वनिः स्फोटश्च इति व्यञ्जको व्यङ्ग्यश्च इत्यर्थः ध्वनिः नाम व्यञ्जकः स्फोटः नाम व्यङ्ग्यश्च शब्दानां व्यङ्ग्यानां सम्बन्धी व्यञ्जकत्वेन यः ध्वनिः स एव महान् अल्पश्च लक्ष्यते सः ध्वनिः एव मध्यमा द्रुत विलम्बित इति महान् अल्पः इति लक्ष्यते व्यङ्ग्यस्तु अभिन्नकाल एव व्यङ्ग्यस्य तु अभिन्नकाल एव तस्य तु कोऽपि कालभेदः नास्ति अन्य सर्वं केवलं कस्य अस्ति एतस्य अस्ति कस्य ध्वनेः ध्वनिः स्फोटश्चेति व्यञ्जको व्यङ्ग्यश्च इत्यर्थः शब्दानां व्यङ्ग्यानां सम्बन्धी व्यञ्जकत्वेन यः ध्वनिः स एव महान् अल्पश्च लक्ष्यते व्यङ्ग्यस्तु अभिन्नकालः एव इत्यर्थः तर्हि तावत्पर्यन्तं तावदेव वक्तव्यमस्ति एतस्मिन् विषये तर्हि अत्र पक्षत्रयम् उपपादितं तत्र प्रथमः पक्षः स्फोटरूप अविभागेन ध्वनेः ग्रहणम् इष्यते इति स्फोटरूपेण सह अविभागरूपेण ध्वनेः ग्रहणं भवति इति प्रथमः पक्षः ध्वनिः असंवेद्यः अस्ति इति द्वितीयः पक्षः अन्यैः ध्वनिः स्वतन्त्रः इति प्रकल्पितः पुनरन्यैः स्वतन्त्रः इति प्रकल्पितः ध्वनेः स्वतन्त्रतया ग्रहणं भवति इति प्रकल्पितः इति ध्वनिग्रहणविषये मतत्रयम् स्फोटरूपाविभागेन ध्वनेः ग्रहणम् इष्यते इति एकं मतम् अन्यैः स्फोटोपलब्धौ ध्वनिः असंवेद्यः इति द्वितीयः पक्षः द्वितीयं मतं पुनरन्यैः इति अस्माभिः योजनीयं पुनरन्यैः स्वतन्त्रः प्रकल्पितः इति तृतीयः पक्षः तस्य पूर्णविवरणं मया कृतम् इदानीं पर्यन्तं श्लोकं पठामः स्फोटरूपाविभागेन ध्वनेर्ग्रहणमिष्यते कश्चिद्ध्वनिरसंवेद्यः स्वतन्त्रोऽन्यैः प्रकल्पितः इदानीम् अग्रे गच्छामः इदानीं वयं ध्वनिभिः शब्दस्य अभिव्यक्ति भवति इति वयम् उक्तवन्तः ध्वनिभिः शब्दस्य अभिव्यक्ति भवति इति वयम् उक्तवन्तः परन्तु सा अभिव्यक्ति कथं भवति इति चेत् तत्र प्रश्नः देवदत्तः ओदनं पचति इति एकं वाक्यम् उक्तमस्ति तर्हि प्रथमोच्चारितेन ध्वनिना शब्दः अभिव्यक्तः भवति तर्हि पुनः अग्रे यद्ध्वनिः भवति तस्य तु उच्चारणं तु व्यर्थमस्ति यदा प्राकृतध्वनि अनन्तरं तत्र वैकृतध्वनिरपि भवति तर्हि एक अन्त्येन ध्वनिना अभिव्यक्ति भवति इति वक्तुं शक्यते वा तर्हि अन्त्येन ध्वनिना अभिव्यक्ति भवति इति भवन्तः चेत् यदा देवदत्तः ओदनं पचति तर्हि ति
इति अनन्तर ति इति ध्वनिना पूर्णवाक्यस्य अवगमनम् अभवत् इति भवन्तः वदन्ति चेत् आद्योच्चारितं सर्वं व्यर्थं, तस्य कोऽपि लाभः नास्ति। कारणं भवतः अवगमनं कदा अभवत् इति भवन्तः वदन्ति ति इति श्रुत्वा अन्तिमम्। आदौ इति वदति चेत् अवशिष्टं सर्वं व्यर्थमिव भवति। यदि अन्तिमध्वनिना शब्दावगमनं भवति इति वदति चेत् आदौ यदुच्चारितं तत्सर्वं निरर्थकं भवति। तर्हि एवं वदति चेत् कथं तत्र अभिव्यक्तिनियमः कः? प्रथमम् उच्चारितं तद् नष्टं भवति। तत्र एवं वदति भवन्तः समुदायेन ध्वनिसमुदायेन अर्थबोधः भवति इति भवन्तः वदन्ति। पूर्णं देवदत्तः ओदनं पचति इति ध्वनिसमुदायः। तेन ध्वनिसमुदायेन अर्थावगमनं भवति इति वक्तुं न शक्यते। ध्वनिसमुदायः इति तु नास्ति एव। किमर्थम्? उच्चारणक्षणानन्तरं तद् नश्यति। उच्चारणक्षणानन्तरम् एकैकवर्णः अपि नश्यति। तर्हि समुदायः एव न रूपीकृतः भवति तत्र। कारणं तत्र समुदायः एव नास्ति। समुदायः कदा भवति? समुदायः सर्वम् एकत्र तिष्ठति चेत् समुदायः भवति। वर्णानां कुत्र समुदायः भवति? भवन्तः देवदत्तः ओदनं पचति उच्चारणं करोति चेत् द ए उच्चारितशब्दः नष्टः, व नष्टः, द नष्टः, तः न। तर्हि कुत्र समुदायः? देवदत्तः ओदनं पचति इति कुत्र तिष्ठति एव समुदायरूपेण? समुदायरूपेण तु न दृश्यते एव। तर्हि समुदायरूपेण न दृश्यते चेत् ध्वनिसमुदायात् अर्थावगमनं भवति इत्यपि वक्तुं न शक्यते। तर्हि प्रथमोच्चारितात् ध्वनेः अर्थावगमनं भवति इति वक्तुं न शक्यते। तर्हि अन्तिमम् उक्तं तत्सर्वं व्यर्थम् इति। अन्तिमेन उक्तं तत् प्राप्तुम् अन्तिमध्वनिना उक्तं ततः अर्थावगमनं भवति इति वक्तुं न शक्यते। तर्हि आदौ यदुक्तं तत्सर्वं व्यर्थम्। ध्वनिसमुदायेन अर्थावगमनं भवति इति भवन्तः वक्तुं न शक्नुवन्ति, कारण समुदायः एव नास्ति। कारणम् उच्चारणकालोत्तरं तस्य नाशः भवति वर्णानां ध्वनेः। तर्हि एवम् अत्र वस्तुतः ध्वनेः द्वारा स्फोटस्य ग्रहणं कथं भवति इति विषये तत्र आचार्यः एकं दृष्टान्तम् उपपाद्य ततः विवरणं कर्तुं प्रयत्नं करोति। तत्र पश्यतु, तत्र अग्रिमश्लोकः, तत् श्लोकं पठित्वा वयम् अग्रे गच्छामः। यथानुवाकश्लोको वा यथानुवाकश्लोको वा सोढत्वमुपगच्छति सोढत्वमुपगच्छति आवृत्त्या न तु सग्रन्थः आवृत्त्याग्रन्थः प्रत्यावृत्तिनिरूप्यते। प्रत्यावृत्तिनिरूप्यते। पुनरेकवारं। यथानुवाकश्लोको वा यथानुवाकश्लोको वा सोढत्वमुपगच्छति सोढत्वमुपगच्छति आवृत्त्या न तु सग्रन्थः प्रत्यावृत्तिनिरूप्यते। प्रत्यावृत्तिनिरूप्यते। यथा अनुवाकः श्लोकः वा सोढत्वम् उपगच्छति आवृत्त्या न तु सग्रन्थः सः ग्रन्थः प्रत्यावृत्तिः निरूप्यते इति। प्रत्यावृत्तिः तु निरूप्यते इति पदच्छेदः। पश्यतु, वयम् एकं श्लोकं पठामः, कण्ठस्थीकरणं कुर्मः। अनुवाकः वा श्लोकः वा। अनुवाकः नाम वेदमन्त्रस्य भागः। अनुवाको नाम वेदमन्त्रस्य समूहः। वेदमन्त्रस्य समूहः वा अथवा कश्चन श्लोकः वा यदा वयम् आवृत्त्या पाठेन, यथा अनुवाकः श्लोकः वा आवृत्त्या, आवृत्त्या इति बहुवारम् आवर्तनं कृत्वा पाठेन, आवृत्त्या पाठेन सः ग्रन्थः
सोढत्वम् उपगच्छति। सोढत्वं नाम सोढुं शक्यत्वम् इत्युक्ते कण्ठपाठः भवति इत्यर्थः। सोढत्वं स्वेच्छया पठनयोग्यताम् उपगच्छति इत्यर्थः। स्वेच्छया कण्ठस्थीकृतः भवति सः। एतत्तु लौकिकः नियमः। 15 वारं भवन्तः पठितवन्तः। तर्हि 15 वार पठनेन सः श्लोकः कण्ठस्थीकृतः। तर्हि कदा कण्ठस्थीकरणम् अभवत्? 15 वारं यदा पठितवन्तः, तर्हि 15 वारं 15तम उच्चारणेन कण्ठस्थीकृतः। तर्हि आद्योच्चारणानि व्यर्थानि भवन्ति वा इति प्रश्नः। तर्हि प्रथमम् उच्चारितं, द्वितीयम् उच्चारितं, तृतीयम् उच्चारितं, ते सर्वे व्यर्थाः भवन्ति वा? तर्हि 15तमवारं यदुक्तं तदेव सत्यं वा? अन्यत् सर्वम् उक्तं तत्सर्वं तेन कोऽपि लाभः नास्ति वा? तथा तु नास्ति। तथा तु नास्ति। तदेव आचार्यः तत् लौकिक उदाहरणेन प्रतिपादयति। यथा अनुवाकः अथवा श्लोकः वा आवृत्त्या पाठेन किं भवति? सोढत्वम् उपगच्छति। सोढत्वम् इति एकः प्रयोगः। सोढत्वम् इति सोढुं शक्यत्वं। सोढुं शक्यत्वं नाम कण्ठस्थीकृतः भवति इत्यर्थः। तत्र वयम् एतत् न गणयामः प्रथमवारं कियत् कण्ठस्थीकृतम् अभवत्, द्वितीयवारम् उच्चारणेन कियत् कण्ठस्थीकृतम् अभवत्। एवमेवम् एकैक आवृत्ति इति गणना न भवति। आवृत्त्या तत्र किं भवति? तत्र एकैक आवृत्त्यां कियत् कियत् अभवत् इति वयं न पश्यामः। प्रथमवारम् उच्चारितं तर्हि कियत् ग्रहणम् अभवत्, द्वितीयवारम् उच्चारितं कियत् ग्रहणम् अभवत्, तृतीयवारम् उच्चारितं कियत् ग्रहणम्। तथा तु न भवति। तथा तु न भवति। तत्र आहत्य आवर्तनम् अर्थात् टोटल पूर्णरूपेण यत् आवृत्ति अस्ति 15 वारं तत् वस्तुतः अध्ययनस्य कण्ठस्थीकरणस्य ग्रहणस्य कृते किं भवति? हृदिस्थं भवितुं कारणं भवति। प्रत्यावृत्ति तु स निरूप्यते, स न निरूप्यते। प्रत्यावृत्ति अर्थात् प्रति आवृत्ति एकैक आवृत्ति मध्ये स न निरूप्यते। अर्थात् कियद् हृदिस्थम् अभवत्, कियद् हृदिस्थम् अभवत्, कियद् हृदिस्थम् अभवत् इति न निरूप्यते। तथा निरूपणं न कर्तुं शक्यते। इदानीम् अहम् एकं श्लोकं तर्हि प्रथमवारम् उच्चारितवान् तर्हि एकः शब्दः अवगतः, द्वितीयवारम् उच्चारितवान् 2 शब्दौ अवगतौ। तथा तु नास्ति। प्रति आवृत्ति तु स न निरूप्यते। स न निरूप्यते। हृदिस्थं कियद् अभवत् इति न निरूप्यते। एवमेव उच्चारिते ध्वनिसमूहे एकैकध्वनिः शब्दज्ञानस्य कृते कियत् भवति इति न चिन्त्यते। तद् पूर्णं भवति। तथा एकैक शब्दस्य एकैकध्वनेः अर्थावगमने कियान् भागः, एकस्य ध्वनेः अर्थावगमनेन कियान् भागः इति तु तथा नास्ति। तथा नास्ति। तत्र केवलं किं भवति? तत्र ध्वनि शब्दग्रहणस्य कारणं भवति तावदेव। यदा 15 वारं वयं पठितवन्तः, 15 वारपठनेन सोढत्वम् उपगच्छति। एवमेव ध्वनेः श्रवणेन शब्दज्ञानं भवति। तत्र प्रथमध्वनेः कियद् अभवत्, द्वितीयध्वनेः कियद् अभवत्, तृतीयध्वनेः कियद् अभवत् इति तु नास्ति। तथा नास्ति इति तस्य आशयः। तदेव आचार्यः तत्र वदति, यथा अनुवाकः श्लोको वा आवृत्त्या पाठेन सः ग्रन्थः सोढत्वम् उपगच्छति इति उक्तम्। सोढत्वम् उपगच्छति। यथा अनुवाकः मन्त्रसमूहः श्लोको वा आवृत्त्या चरमावृत्त्या पुनः पुनः आवर्तनैः इति वा। चरमावृत्ति पुनः पुनः आवर्तनैः वा। अस्मिन् पक्षे आवृत्त्या इति जातावेकवचनं। सोढत्वम् अर्थात् सोढुं शक्यत्वं, स्वीकार्यत्वं, गुरु
उच्चारण अनुच्चारणमन्तरापि यदा गुरु वदतु न वदतु तद् विनापि स्वेच्छया पठनयोग्यताम् उपगच्छति। प्रत्यावृत्ति तु सः अनुवाकरूपः वा श्लोकरूपो ग्रन्थः न निरूप्यते, न बुद्धिविषयो भवति, न सोढत्वं याति यावत् प्रथमाद्य आवर्तने श्लोकस्य स्फुटावभासाभावेपि अनेकावृत्तौ स्फुटावभासः भवति। प्रथमवारम् उच्चारणेन स्फुट अवभासः न भवति, परन्तु अनेक अनुवृत्तौ अनेकवारं तस्य अध्ययनं यदा वयं कुर्मः तर्हि स्फुट अवभासः भवति। एवं प्रत्येकं ध्वनिभिः स्फोटस्य स्फुट अवभासाभावेपि चरमवर्णध्वनिना स्फुट अवभासः भवति इति भावः। स्पष्टमुक्तम्। एवं प्रत्येकं ध्वनिभिः स्फोटस्य स्फुट अवभासाभावेपि एकैकस्य वर्णस्य स्फुट अवभासः नास्ति, तथापि चरमवर्णध्वनिना अन्तिमं वयं यदुच्चारणं कुर्मः तेन स्फुट अवभासः भवति इति भावः। तत्र ध्वनिना किं भवति? स्फोटस्य शब्दस्य स्फुट अवभासः भवति, स्पष्टं ज्ञानं भवति। स्फुट अवभासः नाम स्पष्टम् अभिव्यञ्जकत्वम् इत्यर्थः। अहं पश्यामि तावद् अवगतं स्यात् इदानीम् इति मन्ये। यथा अनुवाकः श्लोको वा आवृत्त्या पाठेन सह ग्रन्थः सोढत्वम् उपगच्छति, प्रत्यावृत्ति तु स न निरूप्यते इति श्लोकस्य अन्वयः। पठामः। यथानुवाकश्लोको वा यथानुवाकश्लोको वा सोढत्वमुपगच्छति सोढत्वमुपगच्छति आवृत्त्या न तु स ग्रन्थः आवृत्त्या न तु स ग्रन्थः प्रत्यावृत्तिनिरूप्यते। प्रत्यावृत्तिनिरूप्यते। एवं रेकॉर्डिंग बंद करो।